नमो नमः। अन्वयक्रमे वयम् अग्रे गच्छामः। कोविदस्य एषः चतुर्थः पाठः इदानीम् अस्माभिः दृश्यते। आरम्भात् पूर्वम् एकदा पूर्वतनान् सर्वानपि विषयान् स्मरन्तः स्वपुस्तकम् उद्घाट्य वयं तत्र चतुर्थपाठस्य अन्वयक्रम इति विभागस्य एतं श्लोकं पठामः। ततः अग्रे स्वस्य अध्ययनम् अनुवर्तयामः। तर्हि श्लोकः। अन्येद्युरात्मानुचरस्य भावम् जिज्ञासमाना मुनिहोमधेनुः गङ्गाप्रपातान्तविरूढशष्पम् गौरी गुरोर्गह्वरमाविवेश इति श्लोकः। कथानकदृष्ट्या यदि पश्यामः, 21 दिनानि अतीतानि सन्ति। महाराजा दिलीपः तस्याः धेनोः सेवां कुर्वन् अस्ति। तस्याः सेवायाः 21 दिनानाम् अनन्तरम् अग्रे किं जातम् इति कथानकस्य भागम् एतेन श्लोकेन वयं स्मरामः। तावत् पदविभागं कुर्मः। अन्येद्युः आत्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनुः गङ्गाप्रपातान्तविरूढशष्पं गौरीगुरोः गह्वरम् आविवेश इति पदविभागः। एतावन्ति पदानि एतस्मिन् श्लोके सन्ति। तत्र दर्शनार्थम् एषः बृहत् शब्दः, किन्तु अत्र कश्चन सन्धिः अस्ति। अन्येद्युः आत्मानुचरस्य इति सन्धिविच्छेदं कृत्वा वयं द्रष्टुं शक्नुमः। अग्रे सर्वेपि शब्दाः सामान्यशब्दाः, सामान्यपदानि। एषः दीर्घः शब्दः यः दृश्यमानः अस्ति, एतत्तु समस्तपदं। तत्र कः समासः, कथं तस्य विवरणम् इति अग्रे वयं पश्यामः। अन्ते यः शब्दः अस्ति गौरीगुरोर्गह्वरमाविवेश, तत्र शब्दत्रयस्य सन्धिरूपेण एकत्रीकरणं जातमस्ति। गौरीगुरोः गह्वरम् आविवेश इति त्रीणि पदानि तत्र अस्माभिः अवगन्तव्यानि। अतः अन्वयः यः अस्ति तम् अन्वयम् अग्रे पश्यामः एतेषां पदानाम् आधारेण। अन्येद्युः मुनिहोमधेनुः आत्मानुचरस्य भावं जिज्ञासमाना गङ्गाप्रपातान्तविरूढशष्पं गौरीगुरोः गह्वरम् आविवेश इति। पदार्थः यः अस्ति, पदानाम् अर्थः, तं वयम् एकदा पठामः। तदा एकैकस्यापि पदस्य कः अर्थः इति अवगन्तुं शक्नुमः। तात्पर्यम् एतस्य कथानकदृष्ट्या एवमस्ति। 21 दिनानि गतानि। 22तमे दिने एका घटना अभवत्। मुनिधेनुः किमर्थमुक्तं? वसिष्ठस्य मुनेः सा धेनुः इति कारणेन मुनिधेनुः नन्दिनी दिलीपस्य भावं परीक्षितुम् इष्टवती। सः तु सेवां कुर्वन् अस्ति, तस्य मनसि सेवाभावः अस्ति वा, कियता प्रमाणेन अस्ति इति परीक्षितुं सा इष्टवती। अतः सा तस्मिन् दिने गङ्गाप्रपाते, गङ्गायाः यत्र प्रपातः अस्ति तत्र बहूनि तृणानि आसन्। तादृशम् एकं महागह्वरं गुहां प्रविष्टवती इति तस्य तात्पर्यं, तस्य श्लोकस्य अर्थदृष्ट्या। अन्वयरचनां पश्यामः। प्रथमं क्रियापदम् अन्विष्टवन्तः। आविवेश इति क्रियापदं, प्रविष्टवती इति अर्थः। का आविवेश? मुनिहोमधेनुः आविवेश इति। कीदृशी मुनिहोमधेनुः इति चेत् जिज्ञासमाना मुनिहोमधेनुः इति। कं जिज्ञासमाना? भावं जिज्ञासमाना। कस्य भावम्? आत्मानुचरस्य
स्वस्य अनुचरः यः अस्ति सेवकः तस्य आत्मानुचरस्य किम् आविवेश इति चेत् गह्वरम् आविवेश। कीदृशं गह्वरं? गङ्गाप्रपातान्त विरूढशष्पं गह्वरम् आविवेश इति। कस्य गह्वरं? गौरीगुरोः गह्वरं। कदा आविवेश? अन्ये द्युः अपरदिने द्वितीयदिने इति अर्थः। अत्र गौरीगुरु इति यः शब्दः अस्ति तत्र गुरु इति यः शब्दः सामान्यरीत्या प्रचलितः शिक्षकः इति अर्थे, अत्र तु गुरु इति शब्दः पित्रार्थे प्रयुक्तः अस्ति। गौरीगुरोः इत्युक्ते गौरी या अस्ति तस्याः पितुः इति अर्थः। तर्हि गौरीगुरोः इति किमर्थम् उक्तम् इत्युक्ते शब्दाः ये संस्कृतभाषायां सन्ति वयं यावतः शब्दान् जानीमः तावन्तः एव शब्दाः सन्ति, तावद्भिरेव शब्दैः काव्यं कृतं स्यात् इति न चिन्तनीयं। संस्कृतभाषायाम् अनन्ताः शब्दाः सन्ति। ते शब्दाः अपि अनेन व्याजेन अस्माभिः पठितुं शक्याः। अतः आगतस्य प्रत्येकं नूतनशब्दस्य वयं स्वागतं कुर्मः। अग्रे पदविवरणं पश्यामः। प्रथमं तु अन्ये द्युः इति अव्ययम्। आत्मानुचर इति शब्दः अकारान्तः पुल्लिङ्गशब्दः, तस्य षष्ठीविभक्तेः एकवचनम् आत्मानुचरस्य इति। भाव इति शब्दः अकारान्तः, तस्य पुल्लिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनं भावम् इति। जिज्ञासमाना इति शब्दः आकारान्तः स्त्रीलिङ्गशब्दः, प्रथमा विभक्तेः एकवचनं तत्। मुनिहोमधेनु इति शब्दः उकारान्तः स्पष्टतया अवगम्यते, उकारान्तः स्त्रीलिङ्गशब्दः प्रथमा विभक्तेः एकवचनं दर्शयति। गङ्गाप्रपातान्त विरूढशष्पम् इति दीर्घः शब्दः चेदपि अस्माकं दृष्ट्या अकारान्तः शब्दः नपुंसकलिङ्गः, तस्य शब्दस्य द्वितीया विभक्तेः एकवचनं। गौरीगुरु इति शब्दः उकारान्तः पुल्लिङ्गशब्दः, तस्य शब्दस्य षष्ठीविभक्तेः एकवचनं गौरीगुरोः इति। गह्वरशब्दः, एषः शब्दः अपि अकारान्तः नपुंसकलिङ्गशब्दः, तस्य शब्दस्य द्वितीया विभक्तेः एकवचनं गह्वरम्। अनन्तरम् अस्माकं क्रियापदम् आविवेश इति। तत्र आ इति उपसर्गः, आङ् इति लिखितमस्ति। आ इति व्यवहारः, उपसर्गस्तु आङ् इति भवति, अतः आङ् उपसर्गः इत्येव वयं स्मरामः। विषधातुः परस्मैपदिधातुः एषः, तस्य भूतकालस्य लिट् लकारस्य परोक्षभूतकालः यः अस्माभिः दृष्टः आसीत् लिट् लकारः, तस्य लिट् लकारस्य प्रथमपुरुषस्य एकवचनम् आविवेश इति। एवं सर्वेषामपि श्लोके विद्यमानानां पदानां परिचयः। अग्रे समासः, एषः महत्त्वपूर्णविषयः। आत्मानुचरः इति शब्दः अस्ति। आत्मनः अनुचरः आत्मानुचरः, षष्ठीतत्पुरुषसमासः। तस्य इति आत्मानुचरस्य। होमस्य धेनुः होमधेनुः, षष्ठीतत्पुरुषसमासः। मुनेः होमधेनुः, पुनः षष्ठीतत्पुरुषसमासः। इदानीम् एषः यः दीर्घशब्दः अस्ति खलु, तस्य समासं पश्यामः। गङ्गायाः प्रपातः, गङ्गाप्रपातः षष्ठीतत्पुरुषसमासः, यथा वयं पूर्वमपि दृष्टवन्तः। गङ्गाप्रपातस्य अन्तं, गङ्गाप्रपातान्तं, पुनः समानः षष्ठीतत्पुरुषसमासः। विरूढं च तद् षष्पं च इति विरूढषष्पं कर्मधारयसमासः। गङ्गाप्रपाते विरूढषष्पं यस्मिन् तत् किं गह्वरम्, अतः बहुव्रीहिसमासः। एवं प्रकारेण
पदद्वयं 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 समस्य दीर्घः शब्दः दीर्घं पदं निर्मितम् अस्ति। गौर्याः गुरुः गौरीगुरुः तस्य गौरीगुरोः इति क्रमेण एतेषां पदानां समासानपि वयं दृष्टवन्तः। अग्रे अग्रिमं श्लोकं पश्यामः। तस्य अनुचरस्य भावं या परीक्षितुम् इष्टवती सा नन्दिनी इदानीम् अग्रे यदा गह्वरं प्रविष्टवती तत्र सिंहः कश्चन ताम् आक्रान्तवान्, तां गृहीतवान्। सा उच्चैः आक्रोशं कृतवती। तदनन्तरं किं जातम् इति अस्मिन् श्लोके वर्णितमस्ति। वयं श्लोकं पठामः। ततो मृगेन्द्रस्य मृगेन्द्रगामी वधाय वध्यस्य शरं शरण्यः जाताभिषङ्गो नृपतिर्निषङ्गात् उद्धर्तुमैच्छत् प्रसभोद्धृतारिः इति। अत्र पदविभागं पश्यामः। ततः मृगेन्द्रस्य मृगेन्द्रगामी वधाय वध्यस्य शरं शरण्यः जाताभिषङ्गः नृपतिः निषङ्गात् उद्धर्तुम् ऐच्छत् प्रसभोद्धृतारिः इति। अन्वयः कथं भवेत् एतेषां पदानां? ततः मृगेन्द्रगामी शरण्यः प्रसभोद्धृतारिः नृपतिः जाताभिषङ्गः वध्यस्य मृगेन्द्रस्य वधाय निषङ्गात् शरम् उद्धर्तुम् ऐच्छत् इति एतस्य अन्वयः। तात्पर्यं किम्? एषः तु स्वयं चक्रवर्ती राजा आसीत्, तस्याः धेनोः सेवां कुर्वन् आसीत्। यदा सः सिंहः तां धेनुं गृहीतवान् तदा स्वाभाविकम् एषः अपमानस्य भावम् अनुभूतवान्। चक्रवर्ती सम्राट् यस्याः धेनोः रक्षणं कुर्वन् अस्ति, सेवां कुर्वन् अस्ति, तां कोऽपि सिंहः गृहीतवान् इति अपमानभावम् एषः अनुभूतवान्। धेनोः आक्रन्दनं यदा सः श्रुतवान् तदा तस्य अपमानः अभवत्। सः शत्रूणां विनाशने पटुः, आश्रितानां रक्षणेऽपि समर्थः। सिंहेन नन्दिनी आक्रान्ता। तत्क्षणे एव दिलीपः सिंहं मारयितुं तुणिरात् बाणं स्वीकर्तुम् इष्टवान् ऐच्छत् इति। स्वाभाविकरीत्या महाराजः स्वयं यस्याः रक्षणं कर्तुं तत्र आगतवान् अस्ति, तां यदि सिंहः गृह्णाति एषः स्वतुणिरात् बाणम् उद्धर्तुम् इष्टवान् इति तस्य तात्पर्यम्। अन्वयरचनां पश्यामः। ऐच्छत् इति क्रियापदं वयं ज्ञातवन्तः। इष्टवान् इति अर्थः। कः ऐच्छत्? नृपतिः ऐच्छत्। कीदृशः नृपतिः? जाताभिषङ्गः नृपतिः। पुनः कीदृशः? प्रसभोद्धृतारिः इति। पुनः कीदृशः? शरण्यः। पुनः कीदृशः? मृगेन्द्रगामी इति। एतावन्ति विशेषणानि सन्ति इति वयम् अवगतवन्तः स्याम। किं कर्तुम् ऐच्छत्? उद्धर्तुम् ऐच्छत्। कम् उद्धर्तुम् ऐच्छत्? शरं बाणम् इति अर्थः। कस्मात् उद्धर्तुं? निषङ्गात्। किमर्थं? वधाय। कस्य वधाय? मृगेन्द्रस्य, सिंहस्य वधाय। कीदृशस्य मृगेन्द्रस्य? वध्यस्य, मारणयोग्यस्य। कदा ऐच्छत्? ततः। ततः इत्युक्ते यदा सः गृहीतवान्
ततः तदनन्तरम् इति अर्थः। एवम् अन्वयरचना अपि अस्माभिः दृष्टा। पदानां विवरणं पश्यामः तर्हि। ततः इति अव्ययम्। मृगेन्द्र इति शब्दः अकारान्तः पुंलिङ्गशब्दः, तस्य षष्ठीविभक्तेः एकवचनं। मृगेन्द्रगामिन् इति अत्र दर्शने मृगेन्द्रगामी इति दृश्यते। ईकारान्तः शब्दः इति कदाचित् भासः भवति, किन्तु सः नकारान्तः शब्दः। मृगेन्द्रगामिन् इति पुल्लिङ्गशब्दः, प्रथमाविभक्तेः एकवचनं तत् मृगेन्द्रगामी इति। वध शब्दः अकारान्तः पुंलिङ्गशब्दः, चतुर्थी विभक्तेः एकवचनं वधाय। वध्य शब्दः अकारान्तः पुंलिङ्गः एव, षष्ठी विभक्तेः एकवचनं वध्यस्य। शर शब्दः एषः अपि अकारान्तशब्दः, पुंलिङ्गशब्दः, द्वितीया विभक्तेः एकवचनं दर्शयति। शरण्य शब्दः अकारान्तः पुंलिङ्गः, तस्य शब्दस्य प्रथमा विभक्तेः एकवचनं। जाताभिषङ्ग शब्दः अकारान्तः पुंलिङ्गः, प्रथमा विभक्तेः एकवचनम्। अग्रे नृपति शब्दः इकारान्तः पुंलिङ्गशब्दः, तस्य प्रथमा विभक्तेः एकवचनं। निषङ्ग शब्दः अकारान्तः पुंलिङ्गशब्दः, पंचमे विभक्तेः एकवचनं दर्शयति। अग्रे उद्धर्तुम् इति अव्ययम् अस्ति। उत् इति उपसर्गपूर्वकं तद् रूपं भवति। धृ इति धातुः, तुमुन् इति प्रत्ययः, अतः तुमुन्नन्तम् अव्ययम् इति वयम् अवगच्छामः। त्वान्ताः तुमुन्नान्ताः इति अस्माभिः पूर्वं पठितं खलु, तादृश एव एषः शब्दः तुमुन्नान्तः इति स्मर्तव्यम्। अग्रे इष धातुः परस्मैपदी भूतकालस्य लङ्लकारस्य प्रथमपुरुषस्य एकवचनं दर्शयति। ऐच्छत् इति रूपम्। अग्रे इकारान्तः शब्दः प्रसभोद्धृतारिः पुल्लिङ्गशब्दः, तस्य प्रथमा विभक्तेः एकवचनं। पदविवरणमपि यदि वयं सूक्ष्मतया पश्यामः, समानविभक्तिः समानवचनं येषां येषाम् अस्ति, सामान्यरीत्या ते सर्वेपि विशेषणविशेष्यभावं दर्शयन्ति इति वयं द्रष्टुं शक्नुमः। समासान् पश्यामः। मृगाणाम् इन्द्रः मृगेन्द्रः, षष्ठी तत्पुरुषसमासः अत्र अस्ति। जातः अभिषङ्गः यस्य सः, जाताभिषङ्गशब्दः बहुव्रीहिसमासं दर्शयति। प्रसभेन उद्धृताः इति तृतीया तत्पुरुषसमासः। प्रसभोद्धृताः अरयः शत्रवः येन सह इति बहुव्रीहिसमासः। एवं क्रमेण वयं कोविदस्य चतुर्थपाठस्य श्लोकेषु अन्वयक्रम इति भागम् अत्र समापितवन्तः। वयं सर्वानपि पुनः एकदा पठामः विषयान्, तेन ते अस्माकं मस्तके स्थिरं तिष्ठन्ति। धन्यवादाः।